श्रीगणेशस्तोत्रम् श्रीगणेशाय नमः। नारद उवाच, प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या वा संस्मरे नित्यं मायुक्कामार्थसिद्धय। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकं लंबोदरं पंचमं च खष्टं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्ण तथाष्टमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपति द्वादश तु गजाननं द्वादशै तानि नामानि त्रिसन्धेयं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत गणपति स्तोत्रम् षड्भैरमासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशय। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशनम् नाम श्री गणेश स्तोत्रम् संपूर्णम्।